या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्री गुरुभ्यो नमः। वन्दे संस्कृतमातरम्। नमः सर्वेभ्यः। अद्य स्वप्नवासवदत्त भासमहाकवेः स्वप्नवासवदत्तम् इति नाटकस्य पञ्चमः अङ्कः। नाटकस्य नाम स्वप्नवासवदत्तम्। एतस्य स्वप्ननाटकम् इत्यपि प्रसिद्धिः अस्ति। भासस्य प्रत्येकनाटके लैक् सिग्नेचर् प्रतिमानाटके प्रतिमागृहं तस्य एव आविष्कारः। रामायणे नास्ति तथा। एषा कथापि मूलकथायां नास्ति। स्वप्नप्रसङ्गः कथासरित्सागरे एषः स्वप्नः उदयनस्य स्वप्नः नास्ति। किन्तु अत्र कवेः चमत्कारः अथवा रङ्गकौशलं यत्र एतेन अग्रिमाङ्कस्य महत् परिवर्तनम् अथवा महत् परिणामः दृश्यते एतेन अङ्केन. So this is a very important anka as it has the dream merging with reality. Kimiti pashyamaha. So Bhasa has exhibited great skill in this swapna drishyam. अत्र पूर्वतन अङ्के यत् प्रवृत्तं तत् किञ्चित् स्मरन्तु. पूर्वं किम् अभवत्? विदूषक उदयनयोः सम्भाषणं. यत् सम्भाषणं वासवदत्ता पद्मावती च चेटी ताः सर्वाः लतामण्डपस्य अन्तः सन्ति. अग्रे तत्र शिलापट्टके विदूषकः उदयनः तौ तत्र उपविष्टौ. का प्रियतमा? पद्मावती तदानीन्तन वासवदत्ता वा इदानीन्तन पद्मावती वा इति विदूषकः पृच्छति. महाराजः वदति कथं वदामि इति एवं सर्वं वदति. तथापि तस्य मनसि यथा वासवदत्ता आकर्षिता तथा पद्मावती न इति भावना स्थूलतया पद्मावत्या ज्ञायते. वासवदत्तायाः महान् सन्तोषः भवति. पद्मावती किमपि स्वस्याः भावनां न प्रदर्शयति. प्रायः अस्मिन् अङ्के पद्मावत्याः शिरोवेदना एव प्रधान अंशः. अत्रत्य अङ्कस्य प्रारम्भः एव पद्मावत्याः शिरोवेदनया आरप्स्यते. सामान्यजनानां प्रथमं शिरोवेदना इत्युक्ते तद् अत्यन्त तीव्र समस्या, पीडाकरी एव. सामान्यानाम् एव पीडाकरी. इदानीं तु सा राजकुमारी पद्मावती, तस्याः शिरोवेदना. किं प्रष्टव्यम्? यदि किञ्चिदपि तेषाम् आरोग्ये व्यत्ययः भवति तद् अत्यन्त महत् वृत्तान्तमेव भवति. तथा अस्ति. प्रायः अत्र पद्मावत्याः शिरोवेदनायाः कारणम् उदयनस्य कथनम् अपि स्यात्. तत् किमपि भासः न वदति. Bhasa leaves so many things to our own imagination. Here Padmavati is suffering from headache. प्रायः सा चिन्तयति अहं तु सुन्दरी अस्मि, युवती अस्मि, सद्गुणसम्पन्ना अस्मि. तथापि उदयनस्य मनसि तथा यथा वासवदत्ता आक्रान्ता अस्ति, सम्पूर्णतया तस्य हृदये आवर्जिता अस्ति, तथा मम स्थानं नास्ति इति प्रायः तस्याः सुप्तप्रज्ञायां in her subconscious mind maybe she has that worry as I am not as dearer as
वासवदत्ता अथवा स्वाभाविक शिरोवेदना अपि स्यात्. The poet nowhere he tells this reason why Padmavati is suffering from headache, but just by the previous act what happened, we may infer that it might be because of that incident. सा सुकुमारी सापि नवविवाहिता, तस्याः मनसि आशाः भवन्ति पत्युः विषये. इदानीं प्रायः तत्सर्वम् अस्ति, अतः इदानीं पद्मावत्याः शिरोवेदना. अत्र प्रथमं प्रवेशकः भवति. पद्मिनिका मधुकरिका इति चेट्यौ. Even look at the names: Padminika, Madhukarika, Kunjarika, Bakulika. Very beautiful names. Even these chetis have. Tatah pravishati Padminika. Bakulavalika. Tadapi asti. Names of the flowers. Something related to nature. Padminika. Sa agachati. Tatra मधुकरिके आगच्छ तावत् शीघ्रं. सा इदानीं मधुकरिकाम् अन्विष्य अत्र आगच्छति. तदा मधुकरिका आगच्छति. हला, इयमस्मि, किं क्रियताम्? हला, दिस् इस् अ वेरी even Padmavati uses this for Vasavadatta to Padmavati, even Cheti Parasparam Tata. It's a very closely when you are addressing somebody. Hala, Iyamasmi, I'm here. Atra asmi. Iyamasmi ityukte, look, I'm here. Tatha. Iyam is, she is referring to herself. Kim kriyatam? Karanam pritchati. Kim karaniyam? Kimartam mama karayati iti. Padminika vadati. Hala, kim na janasi tvam? Bhartradarika Padmavati शीर्षवेदनया दुःखितेति. सा पृच्छति, किं एषा वार्ता भवत्याः कर्णयोः न पतिता वा? किं न जानासि त्वं? किं तादृशी मुग्धा त्वं? भर्तृदारिका पद्मावती अस्माकं राज्ञी अथवा राजकुमारी. अत्र तु इदानीं अत्र मगधदेशे एव वासः तेषाम्, अतः राजकुमारी इत्यपि वक्तुं शक्यते. यदा सा वत्सदेशं गच्छति तदा तस्याः राज्ञी देवी तथा भवति. भर्तृदारिका पद्मावती शीर्षवेदनया दुःखिता इति. सा पृच्छति, किं न जानाति त्वं? किं न जानासि? अस्माकं राजपुत्र्याः शिरोवेदना अस्ति, अतः शीर्षवेदनया पीडिता सा अत्यन्त दुःखिता अस्ति. यदा देहे यत्र कुत्रापि समस्या अस्ति तदा दुःखमेव भवति खलु. अतः मधुकरिका हाधिक् एषा वदति. हाधिक् इत्युक्ते अय्यो, अलास्. हला, गच्छ शीघ्रम्, आर्याम् आवन्तिकां शब्दायस्व. अत्र शब्दायस्व इत्युक्ते कथय इति. आवन्तिकां कथय. आवन्तिका वासवदत्ता. शीघ्रं गच्छ, अत्र त्वरां करोतु. आर्याम् आवन्तिकां शब्दायस्व, तस्यै निवेदय, आकारय अथवा कथय, आह्वय, ताम् आह्वय. केवलं भर्तृदारिकायाः शीर्षवेदनामेव निवेदय, ततः स्वयमेव आगमिष्यति. Look at Padminika's चातुर्य. सा जानाति, पूर्वमपि अहम् उक्तवती, एताः चेट्यः कथम् अत्यन्त इङ्गितज्ञाः भवन्ति, प्रत्युत्पन्नमतयः, and they can read the minds of these people. So she says, केवलं भर्तृदारिकायाः शीर्षवेदनाम् एव निवेदय, किमपि अन्यत् न कथय. पद्मावत्याः शीर्षवेदना अस्ति इति केवलं तत् निवेदय, ततः अनन्तरं स्वयमेव आगमिष्यति. अन्यत् किमपि वक्तव्यम् एव नास्ति. सा जानाति वासवदत्ता पद्मावतीं बहु इच्छति. यदि
तस्याः प्रियसखी शीर्षवेदनया पीडिता अस्ति इति यदा जानाति सा झटिति धावन्ती आगच्छति, स्वयमेव आगमिष्यति। तदा मधुकरी अस्तु, अनन्तरं समीकरोमि। कारिका इत्यस्ति। मधुकरिका पृच्छति, हला किं सा करिष्यति? एषा यदा वदति स्वयमेव आगमिष्यति इति, अस्तु आगच्छेत्, किं सा करिष्यति? पश्यतु, तत्र सा किं करिष्यति इत्यपि वक्तुं शक्यते, किन्तु देर् इस् अ ब्यूटी इन् दिस् फ्रेस्, किं सा करिष्यति। Same thing that we arrange and read, sa kim karishyati. When we speak, sometimes this also matters. Kim sa karishyati? Vasavadatta atra agatya sa Padmavati sa kim vaidya va sa kim karoti iti pruच्छति. करिष्यति इति करोति इत्यपि भवति, करिष्यति तत् साधुप्रयोगः एव। पद्मिनिका वदति, सा खल्विदानीं मधुराभिः कथाभिः भर्तृदारिकायाः शीर्षवेदनां विनोदयति। पद्मिनिका वदति, सा आवन्तिका अत्यन्त चतुरा अस्ति। यतः प्रायः तदा यदा ब्रह्मचारी आगतवान्, अनन्तरं तत्र लतामण्डपे यदा पद्मावत्या सह आसीत्, प्रायः एषा एव पद्मिनिका। सा प्रायः एतस्याः स्वभावं, तस्याः ज्ञानं सा जानाति, यतः उदयनस्य विषये आम् उज्जयिनी जनाः सर्वे तस्य प्रशंसां कुर्वन्ति इति उक्तवती। एवं यत्किमपि भवतु, मध्ये सा एकं वाक्यं सा वदति, चातुर्यपूर्णं वाक्यम् उक्तवती। तत् श्रुत्वा प्रायः पद्मिनिका वदति, सा खलु इदानीं मधुराभिः कथाभिः भर्तृदारिकायाः शीर्षवेदनां विनोदयति। सा इत्युक्ते वासवदत्ता, खलु इत्युक्ते इण्डीड्, डेफिनेट्लि, निश्चयेन, इदानीं नौ, सम्प्रति अथवा अधुना, मधुराभिः कथाभिः सा अत्यन्तनिपुणा अस्ति, कथाः कथयति, येन भर्तृदारिकायाः शीर्षवेदना अपगच्छति। विनोदयति इत्युक्ते she will entertain Padmavati with very interesting, thrilling stories. कदाचित् एवं भवति खलु, यदा आरोग्यं सम्यक् नास्ति तदा अस्माकं प्रियसुहृदः, प्रियमित्राणि, बान्धवाः यदा आगच्छन्ति, ते किमपि हास्यप्रसङ्गं वदन्ति, अथवा भवतः रोगः अथवा अस्वास्थ्यं किञ्चिदपि न, तत्र पश्यतु, तत्र एवम् अभवत्, भवान् अतीव भाग्यशाली, एवं सर्वं वदन्ति। अन्ये केचन भवन्ति पीडाम् इतोपि अधिकमपि कुर्वन्ति, तेषां विषये न वदामि। अत्र अन्यदेकं सुभाषितं स्मरामि, अत्र वासवदत्तायाः विषये, तत्र यत् स्वयमेव आगमिष्यति इति उक्तवती। सज्जनस्य हृदयं नवनीतं यद्वदन्ति कवयस्तदलीकम् अन्यदेह विलसत् परितापात् सज्जनो द्रवति नो नवनीतम् इति एकः कविः वदति। तस्य अर्थः कः? सज्जनस्य हृदयं नवनीतम्। एकः कविः वदति, सज्जनः, सत्पुरुषः यः अस्ति, तस्य हृदयं नवनीतम् इव अत्यन्तकोमलम् इति वदति। अन्यः वदति अलीकं, न तद् असत्यं, यतः अन्यदेह विलसत् परितापात् सज्जनो द्रवति नो नवनीतं। नो इत्युक्ते न, नवनीतं कदा द्रवीभवति? यदा तस्य उष्णता भवति तदा नवनीतं द्रवीभवति, इट् मेल्ट्स्, द बटर मेल्ट्स् when some heat is given or when it is exposed to heat. But अन्यदेह विलसत् परितापात् सज्जनो द्रवति, it is like telepathy. You need not tell that something just by looking at the face, or just as she told, you just tell that Padmavati is suffering from headache, she will know, or she will understand her feeling so well.
So Sajjanasya Swabhavah Katam, it is what, why do you compare their nature with butter? Butter melts only when there is heat, but say, a good person's heart melts even without, when somebody is undergoing some difficult times, just without anything, it melts. Is it not better than that Navanitam? He asks. So अत्र एवं स्मृतवती, अतः उक्तवती सा खलु इदानीं मधुराभिः कथाभिः, प्रायः सा अत्यन्त श्रोत्रिया, बहु पठितवती शास्त्राणि, एतत् सर्वं बै दिस् टैम् पद्मावती वासवदत्तयोः मध्ये एकः अत्यन्त आत्मीयता सञ्जाता अस्ति। अनन्तरं चेटी अपि जानाति, अतः यदि सा आगच्छति, सा अत्यन्त मधुर सरसकथाभिः भर्तृदारिकायाः मनोरञ्जनं करोति। एतेन किं भवति, शीर्षवेदना अपगच्छति, अनन्तरं मनोविनोदः, मनोल्लासः अपि भवति इति पद्मिनिका कथयति। मधुकरिका युज्यते, ओ यस्, होल्ड्स् गुड्, साधु एव। कुत्र शयनीयं रचितं भर्तृदारिकायाः? अस्तु, कुत्र अस्ति? दिस् इस्, one is they are talking amongst themselves, the other is for the audience to know. Kutra shayaniyam rachitam, parikalpitam ityukte, rachitam, where has the bed been made, arranged. Bhartrudarikayaha shayaniyam kutra rachitam? तावदति समुद्रगृहके किल शय्या आस्तीर्णा, आस्तीर्णा इत्युक्ते स्प्रेड्. तत्र दिस् समुद्रगृहका appears in many Sanskrit naटकास्. Even in Malavikagnimitra we had seen Samudragriha. Perhaps this is it can be called as a summer palace, where from all water jets have been are surrounded by water jets, or it can be even a palace built on the banks of a lake, or middle of some like island like thing. The purpose is it will remain cool even in summer. They are royal people, so they can afford to have all this luxury. Samudragrahake kila shayya astirna. Astirna ityukte that spreading of the bed. गच्छ इदानीं त्वम्, अहमपि भर्तुर्निवेदनार्थम् आर्यवसन्तकम् अन्विष्यामि। पद्मिनिकायाः अन्यदपि कर्तव्यमस्ति। प्रथमं मधुकरिकाम् उक्त्वा वासवदत्तां प्रति सन्देशं प्रापय इति वदति। अन्यदपि करणीयं, यतः महाराजः एतत् न जानाति, अतः तस्य ज्ञानं भवेत् अस्मिन् विषये। साक्षात् तं वक्तुं न इच्छति, अतः विदूषकद्वारा उदयनाय सन्देशप्रेषणम्। अहमपि भर्तुः निवेदनार्थं, भर्ता इत्युक्ते अत्र उदयनः, भर्तुः निवेदनार्थम् आर्यवसन्तकम् अन्विषामि। ऐ एम् सर्चिङ्ग् फार् वसन्तक आर्य। आर्य इत्युक्ते इस् द सर्, like though he is the king's friend, therefore that गौरवसूचकपदम् आर्यवसन्तकम् अन्विष्यामि। मधुकरिका सा निष्क्रान्ता, सा गच्छति। एवं भवतु, अस्तु इति उक्त्वा सा गच्छति। पद्मिनिका, कुत्र इदानीम् आर्यवसन्तकं पश्यामि? सः कुत्र स्यात्? कुत्र इदानीं पश्यामि इत्युक्ते कुत्र अन्विषामि? तदा तस्मिन् समये विदूषकः तत्र प्रविशति। पद्मिनिकां विलोक्य विदूषकः वदति। प्रथमं सः एवं मनसि किमपि वदति, अनन्तरं पद्मिनिकां पश्यति सः। अद्य खलु देवी वियोगविधुरहृदयस्य तत्र भवतो वत्सराजस्य,
पद्मावती पाणिग्रहणसमीरितस्य अत्यन्तसुखावहे मङ्गलोत्सवे मदनाग्निदाहो अधिकतरं वर्तते. अयि पद्मिनिका, he notices. पद्मिनिके किमिह वर्तते? Probably you will know this difference. अत्र केवलं ओ, it is पद्मिनिका, then it is संबोधना, स्त्रीलिङ्गे आकारान्त. सः, he is just thinking himself. अद्य खलु, अद्य इत्युक्ते like of late, or maybe today also. Not exactly today it is here. That means now. देवी वियोग विधुर हृदयस्य तत्र भवतः वत्सराजस्य. कथमस्ति वत्सराजः? वासवदत्तया विरहितः आसीत्. देवी वियोग विधुर हृदयस्य, तस्य हृदयपीडा अत्यन्त तीव्र आसीत्. तादृशः वत्सराजः पद्मावती पाणिग्रहण समीरितस्य अत्यंत सुखावहे मंगलोत्सवे. How is he now? It is a figure of speech here. Madanagnihi. So throughout this Swapnavasavadatta Natakam, we see that Vipralamba Shringara. It is Shringara Rasa of 9 rasas, the Shringara Rasa. But there are 2 types of Shringara. Vipralamba Shringara is where the hero and heroine are separated. So through he has been Madanagni Dahaha. He has been that fire of Manmatha love is burning in him, because he has been separated by his very beloved wife. In this situation, पद्मावती पाणिग्रहण समीरितस्य अत्यंत सुखावहे मंगलोत्सवे. So that fire has been fanned. That means it has been ignited. It's a figure of speech here. So the fire, and again when the fire is it has become very like almost to be doused, then slowly if you fan again, that it will get that warmth and it will start glowing. So Padmavati Panigrahana Samirita. Samira is a wind. So with that wind, it has been fanned by that Padmavati's Panigrahana. That is Padmavatya Saha Vivahaha. Tena Atyanta Sukhavhe Mangalotsave तस्य मदनाग्निदाहः अधिकतरं वर्तते. पूर्वं कथम् आसीत् वत्सराजः? पूर्वम् इत्युक्ते विवाहात् पूर्वम् अत्यन्त दुःखितः आसीत्. इदानीं पद्मावत्या सह पाणिग्रहण महोत्सवे विवाहानन्तरं तस्य यत् दुःखम् आसीत् तत् किञ्चित् इदानीं दुःखं न्यूनं जातम्. अनन्तरं तस्य जीवनोत्साहः वर्धितः. सः अधिकतरं वर्तते इत्युक्ते सः पुनः पद्मावत्यां प्रीत्या व्यवहरति. एवं स्वमनसि. This is for us to know that the king is slowly getting affection towards Padmavati. तदा पद्मिनिकां पश्यति. अयि पद्मिनिका, हो, हियर कम्स पद्मिनिका. पद्मिनिके किम् इह वर्तते? अगेन किम् इह वर्तते इज हाउ कम हियर. वेरी ब्यूटिफुल फ्रेज. कथम् अत्र इत्यपि वक्तुं शक्यते. संस्कृत भाषा संपत् यदा पश्यामः, the same expression can be asked in so many different ways. There lies the beauty. Bhasa uses this style, Kalidasa uses another style, but all are Sanskritam only. They and Paniniyam Sanskritam eva. Valmiki Maharshina yad rachitam Ramayanam yadasti. Idanim yah kopi Ramayanam athava anyat kimapi Sanskrita bhashayam rachayati tadapi Sanskritam eva. Kintu व्यत्ययः केवलम् अत्र अस्ति. पदानां येषां पदानां चयनं भवति. Valmiki's this thing I told, it is draksha paka. You have to eat that grape, no peeling, nothing.
So very simple. Yet Ramayana is not that simple. It is a Dhvani Kavya. We may, but even a beginner will understand superficially the meaning of Ramayana. But Dhvani Kavya means there are so many hidden things that Valmiki, without telling, that he leaves it to our assumption, and very beautiful similes, and everything need not be said. I told, a good poet will not speak everything. Even a good movie where there should be more scope for the feelings and some silence. Silence also many times that makes it speaks volumes of so many lines that are spoken loudly. So dhvani kavya is that, like, lot of if you um, watch a great movie directors, what is that, Satyajit Ray, or even in other these things, we come across people who are who their movie speaks a lot, not too much of a conversation. Anantaram kimbavati anantara kavinam राजाश्रये आसन्, महाराजस्य आस्थाने बहवः कवयः आसन्। तदा किं भवति, तयोः मध्ये अथवा तेषां मध्ये यदा बहवः भवन्ति, स्पर्धा भवति। एकः किमपि उक्त्वा महाराजं तोषयति, महाराजः पुरस्कारं ददाति, अन्यः चिन्तयति अहमपि किमपि इतोपि अधिक चमत्कारयुतम् उक्त्वा महाराजं तोषयामि. This is how the language slowly it gets all that. Instead of telling directly, I'll tell like this. I'll use that some different difficult word for synonyms, as you know, this language has in abundance. So maybe slightly that started, and that became this. This has happened with everything in music. You see, that melody has sidelined all these gimmicks on the stage. So more of to attract people, language, music, or everything has taken a different turn. अतः अत्र किमिह वर्तते तद् वक्तुम् एतद् उक्तवती। भाषायाः कथं सरलतयापि यद् वक्तुम् इच्छामः तद् वक्तुं शक्यते संस्कृतभाषया इति। पद्मिनिका वदति, आर्या वसन्तका, किं न जानासि त्वं भर्तृदारिका पद्मावती शीर्षवेदनया दुःखितेति। सन्धि अत्र आर्या वसन्तका, सा विदूषकं दृष्ट्वा वदति, किं न जानासि त्वं, इत्युक्ते किं भवतः अपि एतत् एषा वार्ता भवतः कर्णयोः न पतिता वा, भर्तृदारिका पद्मावती शीर्षवेदनया दुःखिता इति। यतः किं न जानासि इति प्रश्ने एव अस्ति। एषः एकः महान् विषयः, सामान्यविषयः न। अस्माकं राजकुमार्याः पद्मावत्याः शीर्षवेदना इत्युक्ते इदानीं एतत् किं तत्र सर्वत्र दूरदर्शने वा अन्यत्र सर्वत्र इदानीन्तनकाले तद् विद्युद्वेगेन प्रसारः भवति। राजप्रासादे, राजभवने यत्किमपि महाराजस्य वा भवतु, महाराज्ञ्याः वा भवतु, राजकुमार्याः कोऽपि कण्टकं किमपि तस्याः पादे लग्नं भवति इत्युक्ते तदेव महान् विषयः भवति। अतः एषा पृच्छति, इदानीं नवविवाहिता सुन्दरी, इदानीम् इदमिदानीं सा अथवा अग्रे पत्युः गृहं गमिष्यति, तादृशी अस्माकं अत्यन्त सुकोमला, तस्याः शीर्षवेदना, शिरोवेदनायाः वृत्तान्तं, वार्तां न जानाति इति पृच्छति। अनन्तरं शीर्षवेदनया दुःखिता। केवलं शीर्षवेदना इत्युक्ते किं? शीर्षवेदनया दुःखिता इत्युक्ते सा पीडिता, पीडिता, दुःखमपि अनुभवन्ती अस्ति। भवती सत्यं न जानामि, एषः वदति विदूषकः, सत्यं कथम् अहं जानामि, इदमिदानीं भवत्याः मुखतः शृण्वन् अस्मि।
सत्यं न जानामि। तेन हि भर्त्रे निवेदयेनाम्। तेन हि देन् तर्हि भर्त्रे भर्त्रे तत्र रेफ भर्ते इत्यर्थे भर्त्रे करोमि। निवेदय येनाम् इत्युक्ते येषां वार्ताम्। तर्हि शीघ्रं गच्छ, उदयनाय एतां वार्तां निवेदय। एताम् यावदहमपि शीर्षानुलेपनं त्वरयामि। यावत् by then अहमपि शीर्षानुलेपनं, लेपनम् इत्युक्ते आयिण्ट्मेण्ट्, तस्याः शिरोवेदना उपशमनार्थं यदावश्यकं औषधं तद् आनयामि। त्वरयामि इत्युक्ते अहं शीघ्रं गच्छामि। त्वरा is a noun. When you make it, it becomes a verb. त्वरयामि। विदूषकः कुत्र शयनीयं रचितं पद्मावत्याः? पुनः स एव प्रश्नः। कुत्र अस्ति, कुत्र शेते पद्मावती? तस्याः शयनं कुत्र? यतः राजभवने बहवः प्रकोष्ठाः भवन्ति, अनन्तरं अन्तःपुरः अस्ति, एतत् राणीवासः, तत्र एतेषां तत्र कोपगृहमपि भवति राजभवने। अतः इदानीं तु शिरोवेदना, कुत्र गन्तव्यं बहु अनन्तरं उदयनः प्रायः सर्वं न जानाति, यतः सः किमपि राजकार्यार्थम् आगतवान् अस्ति। इदानीं विवाहः सम्पन्नः, अतः कुत्र अस्ति इति न ज्ञात्वा कुत्र गच्छामः अस्मिन् बृहत् राजभवने इति विदूषकस्य प्रश्नः। कुत्र शयनीयं रचितं पद्मावत्याः? सा वदति पद्मिनिका, समुद्रगृहके किल शय्यास्तीर्णा। किल इति केवलं अफ्कोर्स् एवं, तथा किल खलु एतेषाम् अव्ययानां प्रसङ्गानुगुणं किञ्चित् अर्थस्य एवं व्यत्ययः भवति। अफ्कोर्स् इन् द समुद्रगृहका इत्युक्ते अस्मिन् प्रसङ्गे अन्यत्र कुत्र तस्याः शय्या परिकल्पिता भवति? निश्चयेन समुद्रगृहके इति। अस्तु, गच्छतु भवती, यावदहमपि तत्र भवते निवेदयिष्यामि। सः वदति, अस्तु भवती गच्छतु, शीर्षानुलेपनम् आनेतुम् अहमपि शीघ्रं गत्वा महाराजाय निवेदयामि इति। द्वौ अपि निष्क्रान्तौ। अत्र प्रवेशकः पात्रद्वारा तद् उक्तवती यत् अग्रे यत् किं भवितव्यं, किं जातम्, एतत् सर्वम् एतेषां मध्ये एवं भवति, इंटर्लूड् इति। ततः प्रविशति राजा। राजा प्रायः अस्मिन् दृश्ये राजा एकाकी अत्र चिन्तयन् अस्ति स्वस्य विवाहविषये। तस्य मनसि तु सम्पूर्णतया वासवदत्ता एव अस्ति। अतः सः अनन्तरं प्रायः तस्य मनसि किमपि एवं एतद् साधु वा यदहं कृतवान्, पद्मावत्या सह परिणयं कृतवान्, एवं बहु विषयाः सन्ति। अतः सः एवं चिन्तयन् अस्ति। तस्य महाराजस्य मनसि यद् भवति तत् सामान्यतया श्लोकद्वारा एव भवति। श्लाघ्याम् अवन्ति नृपते सदृशीं तनूजां कालक्रमेण पुनरागत दारभारः लावाणके हुतवहेन कृताङ्गयष्टिं तां पद्मिनीं हिमहतामिव चिन्तयामि। श्लाघ्याम् अवन्ति नृपतेः सदृशीं तनुजां कालक्रमेण पुनरागत दारभारः लावाणके हुतवहेन कृताङ्गयष्टिं तां पद्मिनीं हिमहतामिव चिन्तयामि। अन्वयं वदामि। कालक्रमेण पुनरागत दारभारः लावाणके हुतवहेन हृताङ्गयष्टिं श्लाघ्याम् अवन्ति नृपतेः
सदृशीं तनूजां तां हिमहतां पद्मिनीम् इव चिन्तयामि। हृताङ्गयष्टिम् उक्तवती खलु। हृताङ्गयष्टिं श्लाघ्याम् अवन्ति नृपतेः तनूजां सदृशीं तनूजां तां हिमहतां पद्मिनीम् इव चिन्तयामि। आङ्ग्लभाषया प्रथमं वदामि, अनन्तरं कालक्रमेण। अस्तु। As now again in course of time I take up the burden of wedded life, my thoughts revert to virtues of Vasavadatta, the worthy daughter of Avanti king, whose tender frame was burnt into the flames at Lavanaka like a lotus creeper withered by frost. हिमहतामिव पद्मिनीम् इव इति। अस्तु, अत्र अर्थं पश्यामः। कालक्रमेण इत्युक्ते किम्? with the passage of time, एवं कालातिक्रमणेन, कालपर्यायेण, कालक्रमेण पुनः भूयः आगतः दारभारः। दाराः इत्युक्ते पत्नी इति उक्तवती, नित्यबहुवचन पदं। सः चिन्तयन् अस्ति, अत्र सारांशः एवम् अस्ति। अहं कालक्रमेण इत्युक्ते वासवदत्तया सह विवाहं कृतवान्, वत्सदेशम् आगतवान्, तत्र सुखेन अवसम्, अनन्तरम् एवं राज्यात् भ्रष्टः, पुनः लावाणकग्रामे वासः, तत्र वासवदत्तया सह अत्यन्त प्रीत्या जीवनं यापयामि स्म। तत्र अग्निदुरन्तः, तेन यत्र सा विनष्टा। एतत् सर्वं दुःखकर प्रसङ्गानन्तरम् इदानीं पुनः दारभारः, पुनः आगतदारभारः इत्युक्ते पुनः अहं विवाहितः, दारभारः पत्नी, तद् दायित्वं, द रेस्पान्सिबिलिटि, पुनः आगतदारभारः। पद्मावती परिग्रहणरूप भारः इत्युक्ते इट् इस् नाट् बर्डन्, रेस्पान्सिबिलिटि, पुनः आगतदारभारः। Here we have to stop here. Immediately he switches over to Vasavadatta. After some time have been again wedded with Padmavati. Here that word doesn't come, that Agata Darabharaha itself talks about that he has been wedded again. But still, having done that, Lavanake Hutavahena हृताङ्गयष्टिं श्लाघ्याम् अवन्ति नृपतेः सदृशीं तनुजां हिमहतामिव पद्मिनीं तां हिमहतां पद्मिनीमिव चिन्तयामि. Though I have been wedded again after some time, मम मनसि किम् अस्ति? लावाणक इति ग्रामे हुतवहेन अग्निना हृताङ्गयष्टिम् इत्युक्ते her tender body has been engulfed by the fire. हृताङ्गयष्टिम् अवन्ति नृपतेः सदृशीं तनुजाम्. Always he takes Vasavadatta's name with his father's this thing. He has lot of respect for Vasavadatta's father, as he was a very great king. Chanda Mahasena ityukte, he was in those days he was very, very popular. अतः अवन्ति नृपतेः सदृशीं तनुजा, very befitting daughter, सदृशीं तनुजाम् अत्यन्तयोग्यां तनुजाम् इत्युक्ते कुमारीं कथं चिन्तयामि? हिमहतां पद्मिनीम् इव चिन्तयामि. पद्मिनी इत्युक्ते किम्? तत्र कमलपुष्पमपि भवति, कदाचित् पाण्ड् वित् मेनी लोटसस् तदपि भवति. Himahata, always there is a connection between sun and lotus. Himahata, when it is when the sky is covered with clouds, or even this in cold
or in winter season, the rays of sun will not be very intense to make the lotus bloom or blossom. तथा such a tender form. Angayashti ityukte, anga is body. Yashti, that form, that beautiful form. Hutavahena katham sadagda. Yadat yada tam prasangam shrunomi atava yat smarami. He has not witnessed. He has just heard. That itself is unbearable. How much of suffering she must have had. तथा तस्य मनसि तादृशी भावना बहु पुनः पुनः तदेव आगच्छति. She must have really, um, her plight is like that of the lotus that has withered because of the frost or mist or in that cold season. तस्मिन् समये विदूषकः प्रविशति. त्वरतां तावत् भवान् is asking him to hurry up. किमर्थम् इति पृच्छति. तत्र भवती पद्मावती शीर्षवेदनया दुःखिता. पुनः एषा एव वार्ता. तत्र भवती पद्मावती, तत्र पूज्या पद्मावती शीर्षवेदनया दुःखिता. तस्याः अत्र पश्यन्तु, like Chinese whisper, the statement has not changed anywhere. Sarvatra Shirshavedanaya Dukhita eva, that holds good, and where Samudra Grihe. Because sometimes what happens when the same statement travels from one year to another year, that this Vedana would have been a very serious ailment also. Kintu tatha nasti atra Shirshavedana eva asti. शीर्षवेदनया दुःखिता. अनन्तरं दुःखिता तदपि समानम् अस्ति. कैवमाह, का एवम् आह इत्युक्ते naturally he asks ka, not kaha. Naturally, when it is Padmavati's headache, definitely it must have been uttered by one of her attendants. Ataha ka evam aha. Who told you this? Padminikaya kathitam. He told, Vidushaka tells Padminika mam uktavati. Maharajasya punaha एतावत् पर्यन्तं वासवदत्ताविषये स्मरन् दुःखिताः. तस्य तु उभयोः मध्ये सः एवमेव पतितः अस्ति. तत्रापि तस्याः स्मरणमपि कष्टं. पद्मावत्याः विषये यदा चिन्तयति तस्याः किमपि भवति चेत् तदपि कष्टमेव सोढुम्. भोः कष्टं, पद्मावत्याः शिरोवेदना वा? कदाचित् किं भवति, जीवने एकस्यानन्तरम् एकं विपत् यदा आपतति तदा एवं चिन्तनं भवति, किम् एतस्य अन्त्यमेव नास्ति वा? पुनः पुनः एवं भवति. यत्किमपि शुभवार्ता अस्ति चेदपि मनः सर्वदा किमपि अनिरीक्षितं किमपि आपदमेव स्मृत्वा इतोपि अधीरः भवति. तथा अस्ति अत्र महाराजस्य स्थितिः अपि. तत्र उक्तवती खलु वसन्ततिलकवृत्तं पूर्वतन. रूपश्रिया समुदितां गुणतश्च युक्तां लब्ध्वा प्रियां मम तु मन्द इवाद्य शोकः पूर्वाभिघात सरुजोऽप्यनुभूत दुःखः पद्मावतीमपि तथैव समर्थयामि. रूपश्रिया समुदितां गुणतश्च युक्तां लब्ध्वा प्रियां मम तु मन्द इवाद्य शोकः पूर्वाभिघात सरुजोऽप्यनुभूत दुःखः पद्मावतीमपि तथैव समर्थयामि. रूपश्रिया समुदितां गुणतश्च, तत्र अन्वय क्रमेण क्रमशः एव सन्ति पदानि. रूपश्रिया समुदितां गुणतश्च युक्तां प्रियां लब्ध्वा अद्य मम शोकः मन्दः.
मम शोकः मन्दः मन्दः इव. See, this iva plays a very important role here. Mandaha iva, like, not exactly. Mandaha iva. पूर्वाभिघात सरुजः अनुभूत दुःखः पद्मावतीम् अपि तथैव समर्थयामि. पूर्वाभिघात सरुजः अनुभूत दुःखः अपि तत्रापि योजयितुं शक्यते. पद्मावतीम् अपि तथैव तथा एव समर्थयामि. तस्य मनसि एवम् अस्ति. प्रायः भवन्तः अपि श्लोकस्य सारांशं ज्ञातवन्तः. किम् अभवत्? वासवदत्ता अत्यन्तप्रिया आसीत्. सा अग्निदुरन्ते नष्टा. इदानीं कथमपि द्वितीयविवाहः सम्पन्नः. इदमिदानीं मन्दं मन्दं सा अपि पद्मावती अपि मम प्रिया भूयमाना अस्ति इव. That like she is also becoming closer, and even my sorrow is become as if it is lessening. In such a situation, if I lose Padmavati, then I might lose Padmavati. Maybe this is some action replay that happened with Vasavadatta. Maybe that is the same thing is happening with Padmavati. My marriage with a wife endowed with virtues and beauty of form had softened somewhat my grief today. Somewhat, that Eva. Though the former wound still, uh, though the former wound still rankles in my heart. Having tasted once the bitter cup of misery, uh, that means I'm led to anticipate a like fate for Padmavati also, or a similar situation for Padmavati. रूपश्रिया सा कथमस्ति? रूपश्री इत्युक्ते सौन्दर्यश्रीः, सौन्दर्यशोभा अस्ति तस्याः. रूपश्रिया समुदितां संयुक्तां गुणतश्च युक्तां. गुण किं? सः दृष्टवान् अस्ति, सा दया सम्पन्ना, दाक्षिण्यवती, अत्यन्त. अनन्तरं ब्रह्मचारिणः विषये वा भवतु, तद् राजभटानां विषये, अनन्तरं दानशीला अस्ति. एवं सद्गुणाः सन्ति. तादृशां युक्तां सहितां प्रियां पद्मावतीं लब्ध्वा सम्प्राप्य किञ्चित् मम समाश्वस्तः अस्मि. I have been to some extent I have been किञ्चित् आश्वस्तः अस्मि इति तत्र भावः. इदानीं मे शोकः. तादृशस्य a person who was slowly attracted to Padmavati's Rupa, Sadguna and other virtues, have been slowly drawn towards Padmavati, and by doing so, Mama Shokaha, Mama Dukkham, यत् पूर्वं वासवदत्ता विरहेण प्राप्तं मन्दः इव, एवं किञ्चित् न्यूनः जातः इव. किन्तु इत्युक्ते तत्र पूर्वाभिघातसरुजः रुजा इत्युक्ते वेदना, सरुजः इत्युक्ते पीडासहितः. पूर्वाभिघातसरुजः, पूर्वं वासवदत्ता विषये यत् अभवत् तादृश अनुभूतदुःखः. This refers to Udayana. It's an adjective. Anubhuta dukkha. I have lost her and have been put to lot of grief. Tadrishaha aham. मम शोकः मन्दः तादृशः अहम् उदयनः. पूर्वाभिघातसरुजः, पूर्वं यद् अभवत्
पूर्वं यत् प्रवृत्तं तादृश अस्वास्थ्यकरघटनां घटनया अनुभूतदुःखः, अहं दुःखम् अनुभूतवान् अस्मि। इदानीं पद्मावतीमपि तथैव समर्थयामि। पद्मावतीम् इत्युक्ते इदानीं नवविवाहितां पद्मावतीमपि तथैव इत्युक्ते प्रायः एतामपि अहं नष्टं प्राप्नोमि, एतस्याः अपि प्रायः तथैव किमपि विनाशकरी परिस्थितिः भवति वा इति। पद्मावतीमपि तथैव इत्युक्ते दट् स्पीक्स् आफ् दट् सिमिलर् इन्सिडेण्ट्। समर्थयामि सम्भावयामि, I presume or I assume or my mind is very I anticipate some similar incident with Padmavati also iti vadati. अस्तु, अत्र स्थगयामः। प्रश्नाः सन्ति चेत् पृच्छन्तु। पूर्णिमा। नमो नमः महोदय। श्लाघ्यम् इत्युक्ते श्लाघः इत्युक्ते अत्यन्त उत्तम। श्लाघनम् इत्युक्ते प्रशंसा। श्लाघ्य praise worthy, who is very good. तथा। And why Padmavati asks the other Sevika that don't tell no, it is not Padmavati, Padminika. It is the attendant's name. Yes, sorry. Why that Padminika asks other Sevika that don't say anything else than headache to she doesn't don't tell. What she says is just tell that Padmavati is not well. Yes. Padmavati has a headache. She will understand everything. That is the beauty there. It is not, she will not don't tell anything. You but just what tell. Is her intention? What is her intention? No, she has no intentions. She understands that Vasavadatta, that Avantika. Now we cannot talk that Vasavadatta. That Avantika is so close to Padmavati. Don't we talk like this? You just tell him that I want to see him. Then you will know the situation. You would have assumed the situation, like similar this thing. You just tell that Padmavati is not well. She is suffering from headache. That is enough. Then she'll come running. That means that shows how close is Vasavadatta or Avantika with Padmavati. That shows that how much she cares, her concern towards Padmavati. That's all. Okay, clear. धन्यवादः महोदय। अस्तु, पूर्णिमा, अन्या पूर्णिमा। भगिनी, पद्मावती पाणिग्रहण समीरितस्यात्यन्त सुखावहे। तत्र किञ्चित् दीर्घपदमस्ति, अतः तत्र किं करणीयं, किञ्चित् पदं पृथक् कृत्वा पद्मावती पाणिग्रहण, पद्मावती पाणिग्रहण समीरितस्य अत्यन्त सुखावहे। समीरितस्य, Samira is wind. When you fan the fire, it will burn more brightly. So his Madanagni, that the love that he had for Vasavadatta, that was doused after her that fire incident. Like now she is dead, according to Udayana. So that has been fanned with Padmavati. Now after the marriage, slowly that wind, how is it? How is the wind? Very pleasant. That has fanned the fire within him. Slowly he is getting attracted to Padmavati. That's Padmavati.
Okay. पद्मावती पाणिग्रहण समीरितस्य Samiritasya अत्यंत सुखावहे मंगलोत्सवे. Atyanta Sukavahe. Very very beautiful time. This is very beautiful time, as that sorrow has been forgotten, and slowly that place has been occupied by the love Padmavati. towards Padmavati. And how do you split Nivedayanam? Nivedayanam. Nivedaya enam. Enam, Nivedaya? etam. Esha shabda has two forms. Etam, Okay. enam. So, Enam. Nivedaya enam. Enam. And one more. Hmm. Vidushakaha. Purvabhighata Saruja. Purvabhigata, just this previous, now what I Yeah. thought. How do you split that? Purvabhigata Sarujaha, that is one word. Oh. Then? Purvabhigata Sarujaha. Ruja, anything talks about roga. Roga means ailment. Purvabhighata Sarujaha, that has been experienced previously. Sarujaha, that Vedana Sahitaha ityartaha. Anubhuta Dukkhaha. Purvabhighata Sarujaha api Anubhuta Dukkhaha. Api Api Anubhuta Dukkhaha. Dukkhaha is there. Api Anubhuta Dukkhaha. So Sarujaha means I can say Abhavat? No. Sarujaha is with pain, with pain. some disease or ailment, or with some unpleasant. Ruk means always it is roga. Purvabhigata Ruk means roga. Here roga in the sense it is not disease, pain. Yeah, pain. Purvabhigata Sarujaha means once I was hit, Abhighata Sarujaha, I was hit by this unpleasant incident. Oh, that Abhighata is Abhavat. Abhighata have been hit. Hit. Astu Madhya. Dhanyavada. Swagatam. Rama Mahodaya. महोदय भवत्याः स्लैड् मध्ये शब्दायस्व इत्यासीत् मम पुस्तके तु शब्दापय इति दत्तम् उभयमपि साधु सत्यं द्वावपि मध्यमपुरुष एकवचने एव स्तः शब्दायस्व तत् शब्दायते शब्दापय शब्दापय अपि साधु एव कथय इति तस्य अर्थः तावदेव अस्तु महोदय पाठान्त यतः Swapnavasavata especially, this has so many people, not only Devana Samskrita Bhashaya Vyakyanani, Anya Bahu Videsha Bhashayamapi etasyaha Anuvadaha Kritaha Santi. And the problem with manuscripts is like why we get so many versions. The reason is they were written by hand, like people, scribes. There were scribes who used to make copies. Yes. And earlier, even in Ramayana, that is why for Ramayana and Mahabharata, this which is that Pune Oriental Research, this thing, there they have brought out the critical edition. So critical edition means they will study all the available manuscripts, all available books printed. Then they will come to Kim Sadhu, Kim Asadu, that sarvam. Sometimes some interpolations might be there. Looking into all this, they will bring out a copy. Then while copying, what happens? You might have, I think I had mentioned this somewhere in my class. You have heard of this word makki ka makki. That word, why does it come? Makki is one insect. Yes. That sometimes
between two pages that would have been pressed and that would have dried and made a Yeah. special appearance, like that wings and all, like on the line. Yes. So the scribe, they need not know the language, the content of the what they are copying. Kavyam, Their yeah. job is to copy from one to another. Yes. In olden days, very affluent people, they use, like nowadays, they gift to all people some sari, something, some utensil like that. They used to give copies of Mahabharata, Ramayana. They used to, for special people, they used to get copies done by these scribes. So lot of people will be appointed for this. So they will see from one version and copy. So makki ka makki, if there is some makki there, they will copy the design without knowing what it is. This happens, isn't it? So this different the reason for different versions. This might be one of the reasons. So, but भवत्या एकं meaning wise, सुभाषितं उक्तं हाँ, पुनरपि वक्तुं शक्यते वा? किं सज्जनस्य एतद् वा? वदामि तत्र किं सुभाष सज्जनस्य हृदय. Can you please mute? Somebody is talking. I think it is. सज्जनस्य हृदयं नवनीतं. प्रथमपादे यद्वदन्ति कवयस्तदलीकम्. द्वितीयपादे सज्जनस्य हृदयं नवनीतं यद्वदन्ति कवयस्तदलीकम्. तृतीयपादे अन्यदेह विलसत् परितापात्. अन्यदेह विलसत् परितापात्. चतुर्थपादे सज्जनो द्रवति. सेपरेट वर्ड, सज्जनो द्रवति नो नवनीतम्. Oh, सज्जनो द्रवति नो नवनीतम्. नो इज नथिंग बट न. अव्यय नाम नो इत्यपि अस्ति. आङ्ग्लभाषायां नो अस्ति खलु, संस्कृतभाषायामपि नो एव. तदेव. धन्यवादः महोदय. स्वागतम्. कोहम नाम किं महोदय भवतः? कोहम. नाम एव कोहम वा? Kutsa to Koham. I don't know. That screen name is wrong. It's only Koham. Okay. न भवतः नाम किम्? मम नाम बालसुन्दरम्. बालसुन्दरम्. अस्तु. तद्दिने अपि पृष्टवती, क्षम्यतां, मम विस्मृतवती. अस्तु क्षम्यताम्. कुत्र अस्ति महोदय भवान्? अहं पुणे नगरे अस्ति. अस्तु. मम प्रश्नमासीत् पाणिग्रहण. One second. Purnima, can you mute? Now speak, Mahodaya. नमः. मम प्रश्नमासीत् किं प्रयोगम् अत्र पाणिग्रहण समीरितस्य अत्यन्तं सुखावहे. Sukhavahe is what? Sukhavaha is very, very many times. Very. Madhyam Uttama Purusha Ditya. No, nothing. Sukhavaha is, it's a noun. Sukhavaha samayaha. Sukhavahe Mangala Utsave. That is Saptami Vibhakti. Saptami Vibhakti, okay. Sukhavaha is that gives sukha. Oh, it's not Sukhavahe, Sukhamahe, no. No, not like Upasmahe. No. Not like that. Okay. No, it's okay. If you have any doubt, that sometimes like because of the similarity, you might get that doubt, but it is not. It's a noun in Saptami Vibhakti. Okay. Dhanyavad. That was my doubt. Astu. Divija iti va? Divija. श्रूयते वा? श्रूयते. दिविजा सत्यं वदतु. महोदय एकं वाक्यम् आसीत्
तेन हि भर्ते निवेदयेनाम् अत्र भर्ते भर्त्रे दोषः अस्ति, भर्त्रे भर्त्रे इति भवित्। अहम् उक्तवती दट् रेफैस् so भर्त्रे। what is the root word here of bhartre? Is it Bharta. bhartri? Bharta is the word Rikaranta. Bhartre is Chaturthi Vibhakti. Okay, Like Pitre, Chaturthi Pitre, okay, Bharta. okay, got it. And also one more thing. In the shloka, Rupa Shriya Samuditam Gunatascha Yuktam. Atra Gunatascha ityukte कः मूल शब्दः कः अस्ति? Gunataha talks the fifth case because of that, because of her virtues. Gunataha yuktam ityukte sahitam iti. So with yuktam tritiya Yuktam is dvitiya vibhakti. Don't go by the, don't let us not discuss all that. Sahitam iti artah. Gunataha ityukte gunaihi, daya dakshinyadi gunaihi yuktam sahitam. okay. अस्तु, अन्य अधिकाः सन्ति। नारायणस्वामी नमस्ते। नमस्ते। विनोदयति शब्दस्य धातुः कः? नुद् इति धातुः। नुद् वि इति तत्र उपसर्गः। विनोदः। धन्यवादः। चित्रा नमस्ते महोदय। मम प्रश्नद्वयमस्ति। नाटके सर्वत्र अहं पश्यामि स्त्रीणां भाषा प्राकृतभाषायाम् अस्ति। स्त्रीणां संलापः किमर्थं तत्? विदूषकः अपि सः अत्र वसन्तकः उदयनस्य मित्रम् अस्ति। अत्र पश्यतु, इदानीं वयं गृहे किं वयं कथं बालैः सह कथं सम्भाषणं कुर्मः? अत्यन्त यथा ग्रान्थिकभाषा यथा अस्ति तथा कुर्मः वा स्त्रियः सामान्यतया? वयं बालभाषया कदाचित् तदा व्यवहरामः। विदूषकः अपि तैः तथैव करोति, किन्तु परन्तु उदयनस्य सह वार्तालापमपि प्राकृतभाषायाम् अस्ति। किमर्थम् इति कारणं केवलं भाषायाः तत्र भाषाद्वयस्य तथा श्रोतॄणामपि किञ्चित् अन्यभाषा एवं भवतु इति शृण्वन्तु इत्यपि स्यात्। I'm just assuming and telling. And also every person has a different style of speaking. विदूषकः प्रायः प्राकृतमेव इच्छति अधिकं, किन्तु महाराजस्य like when they come to some position, they cannot speak in a very loose this thing. That loose talk cannot happen, isn't it? So it is always Sanskrit. Others, it is optional. That doesn't mean Rani Maharagni संस्कृतं न जानाति, स्त्रीपात्राणि तथा नास्ति। ते अपि जानन्ति, किन्तु ते न वदन्ति। नाटके किञ्चित् लोको भिन्नरुचिः, अनन्तरं नाटकं सर्वेषां मनोरञ्जनार्थम् अस्ति खलु। अतः प्रायः सर्वे शास्त्रम् अधीत्य न आगतवन्तः स्यात्, मनोरञ्जनार्थम् आगच्छन्ति। तेषामपि प्रायः तद्दिनेषु प्राकृतमेव अधिकतया प्रचुरभाषा इति तथापि भवति। अनन्तरं द्वितीयप्रश्नमासीत्, कथासरित् सागरे अपि वासवदत्तायाः उदयनस्य कथा अस्ति। एवं चेत् किं ग्रन्थं पूर्वम् आसीत्? भासस्य नाटकं वा नो चेत् कथासरित् सागर? डेफिनेट्ली
No, Ah. this thing. Even before Katha Sarit Sagara, it is Gunadhya's Brihat Katha. That was written in a the language called Pishacha Bhasha. Paishacha Bhasha. That was Um, the language spoken in that region. Okay. Paishacha, less like the dialect, local dialect, maybe tribal language. Because I heard in the first lecture you No, that told was the gist earlier. of. Yeah. So I have a book in my mother tongue, Tamil Bhasha. Peramkatai. Yeah. There I read all this this thing, That whatever is you also said. the same this thing, Tamil version of Katha Sarit Sagara. Last Kishoracharya, Anantaram Samapayamah. Adya. Astu, dhanyavadah. I have one question, ma'am. My question is the word Bhamini. That was the shloka in the 7th shloka in Chaturthanka. Chaturthanka. There is the word Bhamini. Kim? Word Bhamini. Look at the shloka, the 7th shloka of the Chaturthanka that was discussed the last class. I'll read it. Patatu kinchit. I'll read it now. I'm also looking for it. Bhamini is it? Yeah. That Bhamini is actually one who has kopa. The literal meaning is kopanashile. He kopanashile tatha. He Bhamini ityukte. If somebody is especially with the lovers, if one is angry, if the heroine is angry with the hero, that word Bhamini is used. So he uses very lightly for Padmavati. That's all. Okay, but my question is slightly different. See, if you look into the dictionaries and everything, it's spelled with a dirgha E. But here it is. Okay. Now, Bhamini. No, sir. Bhamini is addressing. When you are addressing Sambodhana, that dirgha becomes Hrasva. That's like. So that is what I did not understand. Thank you. Like if it is Saraswati, she is Saraswati. Hey Saraswati means it becomes Hrasva. That's right. In Sambodhanam, like the Devi. Yeah, okay. I understand that. Yeah, thank you very much for clarifying that. That spelling, no problem, sir. I thought it's an old spelling. No. My pleasure, sir. Thank you. Sarve bhavantu sukhinah, sarve santu niramayaah, sarve bhadrani pashyantu, ma kaschid dukkha bhag bhavet. Om Shanti Shanti Shanti. Dhanyavadaha. Shubharatrihi. Parashvaha. Punaha. Sarda Shadvadane Milam.